ी जये हरिः ओम् अश्वस्य दवा वृष्णाः जगदा धूपयामि देवय जने पृथिव्याः मघायत वा मा गस्य तवा शीर्ष्णे धूपमा ग्रापयामि अग्निर्ज्योतिकाज्योतिखमान् रुक्मु वर्चसा वर्चसवान् सहस्रदा अतिदहस्रायत्वा दीपं दर्शयामि दीपानान्तरेण महानैवेद्यं निवेदयामि ॐ राणदाः बाणदाव्याणदा प्रजोदा बरिमोदाः अन्यास्ते असमत्त बन् दुहेतयः पावगो असमभ्य शिवो भव चतुरस्र कृत्वा तदुपरि नैवेद्य पात्रम् निधाय गायत्री पात्रान् प्रोक्षयेत् द्वरदे न परिहृञ्जामि नैवेद्यम् निवेदयामि ॐ प्राणाय स्वाहा ॐ अपाणाय स्वाहा ॐ प्राणाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः नैवेद्यमध्ये वाणीयम् समर्पयामि पुनर्नैवेद्यं निवेदयामि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्याणाय स्वाहा ॐ प्राणाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः नैवेद्यं समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि शेषोपचारार्थे प्रार्थनापूर्वकं नमस्कारं करोमि तथा च मङ्गल आरार्तिक्यदीपम् दर्शयामि